इदम् आकाशवाण्याः दिल्लीकेन्द्रमस्ति। संस्कृतसौरभम् इति कार्यक्रमस्य अन्तर्गतं श्रूयतां परिचर्चाः, यस्य विषयः अस्ति संस्कृतसाहित्ये हास्य परिहासः इति। अस्माभिः सह वर्तते अनेकशास्त्रव्युत्पन्नः विश्वश्लाघ्यचरितः नैकसंस्कृतसाहित्यकार्यक्रमाणां कर्णधारः विपुलसंस्कृतवाङ्मयराशेः विरचनसम्पादननिरतः अद्यतनसंस्कृतसौरभम् इति कार्यक्रमे सम्भाषणार्थम् उपस्थितः अतिथिः जवाहरलाल नेहरू विश्वविद्यालयस्य संस्कृताध्ययनकेन्द्रस्य प्रोफेसर उपेन्द्रराव महोदयः। स्वागतीकरणाय अवसरं प्राप्य अयं युवराजः भट्टराई साक्षात्कारत्वेन आत्मानं परमधन्यमनुते। मान्य महोदय, संस्कृतसौरभम् इति कार्यक्रमे हार्दम् अभिनन्दनमस्ति। नितरां प्रसन्नोऽस्मि। स्वस्ति भवते। महोदय, अद्यतन अस्माभिः परिचर्चा विषयः स्वीकृतः अस्ति संस्कृतवाङ्मये हास्यरस, तत्रापि हास्यपरिहासः च। तर्हि संस्कृतवाङ्मयस्य हास्यरसकेन्द्रिते अस्मिन् परिचर्चा कार्यक्रमे सर्वादौ अहं ज्ञातुमिच्छामि यत् संस्कृतवाङ्मये रसत्वेन किं ज्ञायते, तत्र किं किमस्ति रसविषये वर्णितमिति। धन्यवादाः। शोभनः प्रश्नः। वस्तुतः रसविषये बह्वी चर्चा विद्यते संस्कृतसाहित्ये। यदि रसस्य व्युत्पत्तिं वयं ज्ञातुमिच्छामः तर्हि व्युत्पत्तिरपि लभ्यते। तत्र रस्यते आस्वाद्यते इति रसः। एवं रस आस्वादनस्नेहयोः इति धातोः एवं चौरादिकात् रसयतेः कृत्य ल्युटोः बहुलम् इत्यनेन कर्मणि बहुलके अच् प्रत्यये निष्पन्नोऽयं शब्दः एवं आस्वादनीये अर्थे वर्तते। एवं आस्वादनीयः अर्थः च न आम्रचूतादिफलं किन्तु रत्यादिः चित्तवृत्तिः। ततश्च आस्वादनीयो रत्यादिः रसः इत्युक्तं भवति। एवम् अस्तु, रसविषये भवद्भिः प्रतिपादितमत्र। आचार्यवर, तत्र षड्रसाः भोजनमध्ये प्रसिद्धाः सन्ति, तथैव ते नवरसाः अद्य साहित्ये विशेषरूपेण प्रसिद्धाः सन्ति। के च ते नवरसाः, तेषां को वा भेदः अथवा किं वा कार्यं, तद्विषये अपि किमपि प्रतिपादितं? सत्यं। तत्र रसानां विषये भरतेन महामुनिना प्रतिपादितं यत् अष्टौ एव रसाः इति। तत्र मम्मटेनापि सा एव कारिका उद्धृता काव्यप्रकाशे। एवं तत्र मम्मटेन उक्तं शृङ्गारहास्यकरुणा रौद्रवीरभयानकाः बीभत्साद्भुतसंज्ञौ च इति अष्टौ नाट्ये रसाः स्मृताः। वस्तुतः एषा कारिका भरतस्य नाट्यशास्त्रे 6 अध्याये 16तमा कारिका विद्यते। एवं परन्तु भवता एकः विषयः ज्ञातः स्यात् यत् अस्मिन् शान्तरसः एव नास्ति। एवं एवं शान्तरसेन विना अष्टौ रसाः भवन्ति संस्कृतसाहित्ये। केचन आलोचकाः, केचन काव्यशास्त्रस्य प्रणेतारः एवं शान्तरसस्यापि रसत्वम् अङ्गीकृतवन्तः। ते उक्तवन्तः निर्वेदस्थायिभावोऽस्ति शान्तोऽपि नवमो रसः। एवं प्रकारेण इति लिखन्तः शान्तरसस्यापि प्रतिपादनं ते कृतवन्तः। अनन्तरम् अन्ये तु भक्तेः अपि रसत्वं स्वीकृतवन्तः। परन्तु भक्तेः रसत्वम् अलङ्कारशास्त्रापेक्षया धार्मिकक्षेत्रे अधिकरूपेण विद्यते। तत्र गौडीयवैष्णवपरम्परायां भक्तेः अपि रसत्वं ते प्रतिपादितवन्तः। अपरे तु वात्सल्यस्यापि रसत्वं स्वीकृतवन्तः। एवं तत्र रसानां संख्या भिन्नरूपेण विद्यते। परन्तु एकः विषयः अत्र ज्ञातव्यः। यद्यपि अस्माकं प्रधानरूपेण हास्यरसविषये अद्य वयं चर्चां कुर्मः, तथापि वयम् इदानीं मम्मटस्य कारिकां पठितवन्तः। तत्र कारिकायां यद्यपि अष्टौ एव रसाः सन्ति, परन्तु मम्मटः अनन्तरं काव्यप्रकाशे एव स्वयमेव कथयति निर्वेदस्थायिभावोऽस्ति शान्तोऽपि नवमो रसः इति। शान्तस्यापि ते रसत्वं स्वीकृतवन्तः। तत्र विद्यते हास्यरसः। हास्यरसः अपि अत्यन्तमहत्त्वपूर्णः कश्चन रसः। एकवारं भवता चिन्तनीयं यत् कोऽयं रसः इति। वस्तुतः रसः इति सर्वैरुच्यते, परन्तु रसः इति नाम कः इति मम विचारे रसः इत्युक्ते आनन्दः एव। तदर्थमेव उपनिषत्सु रसो वै सः इत्युक्तं। संसारे सर्वेपि मानवाः आनन्दस्य प्राप्त्यर्थमेव जीवन्ति। किमर्थमित्युक्ते आनन्द एव भगवान् अस्ति, आनन्द एव ईश्वरः। आनन्द्याद्येव खल्विमानि भूतानि जायन्ते इति तैत्तिरीयोपनिषदि उक्तं। सत्यं। सः आनन्दः एव सांसारिकानां
रसरूपेण विद्यते। सांसारिकाः सामान्यरूपेण नवविधान् रसान् ते सर्वदा अनुभवं कुर्वन्ति। तर्हि एते आनन्दः अपि भिन्नभिन्न अवस्थासु भिन्नभिन्नरूपेण भवति। कदाचित् शृङ्गारस्यापि आनन्दः भवति, सः रसः भवति, कदाचित् हास्यस्य रसः भवति। इदानीम् एवं प्रकारेण एते सर्वेपि रसरूपेण विद्यन्ते। अस्माकं जीवने एते रसाः भवन्ति, परन्तु रसानाम् उद्भावकाः कवयः भवन्ति। अस्माकं वयं यस्मिन् संसारे वयं जीवामः तस्य संसारस्य कर्ता एव कविः अस्ति। यतोहि अपारकाव्यसंसारे कविरेव प्रजापतिः। यथास्मै रोचते विश्वं तथैव परिवर्तते। ब्रह्मणः संसारः अस्ति एव, परन्तु ब्रह्मणः संसारः यन्त्रवत् प्रचलति, परन्तु नियतिकृतनियमसहितः सः संसारः, परन्तु कवेः संसारः नियतिकृतनियमरहितः संसारः। एवं प्रकारेण अस्माभिः रसानां विषये ज्ञातम्। अस्तु आचार्य, यद्यपि भवद्भिः प्रतिपादितं यत् समेषामपि रसानां महत्त्वं तत्तत् स्थलेषु अस्ति एव, यथा शृङ्गारस्य, यथा शान्तस्य, अन्यच्च अपि, किन्तु नवरसेषु हास्यरसस्य किमस्ति माहात्म्यं? सत्यं। तत्र प्रथमम् अस्माभिः ज्ञातव्यं यत् इतः पूर्वं यथा मया उक्तं तथा अस्माभिः अवगन्तव्यं यत् अत्र अष्टौ यदि रसाः भवन्ति अथवा नवरसाः ये सन्ति, तेषां रसानां नव स्थायिभावाः अपि सन्ति। हास्यरसस्य हासः एव स्थायिभावः। रत्यादयः अष्टौ रसाः इति काव्यप्रकाशे उक्तं, तस्य अष्टौ स्थायिभावाः अपि सन्ति। रतिर्हासश्च शोकश्च क्रोधोत्साहो भयं तथा जुगुप्सा विस्मयश्चेति स्थायिभावाः प्रकीर्तिताः। एवं तत्र द्वितीयः अत्र स्थायिभावः हास्यरसस्य स्थायिभावः अस्ति, सः हासः अस्ति। तत्र अस्माकं काव्यशास्त्रे तत्र काव्यप्रपञ्चे उक्तं, कदाचित् भवता श्रुतं स्यात्, भासो हासः कविकुलगुरुः कालिदासो विलासः इति। तत्र सरस्वत्याः हासः अस्ति भासः इति। एवं सत्यं। स एव हासः अत्र स्थायिभावरूपेण तत्र अस्ति। एषः स्थायिभावः यदा उद्बुद्धः भवति तदा हास्यरसस्य तत्र उद्दीपनं भवति, हास्यरसस्य उत्पत्तिर्भवति, उद्भावितः भवति हास्यरसः। तत्र कथं रसस्य उत्पत्तिः इत्युक्ते तत्र उक्तमेव भरतेन विभावानुभावो व्यभिचारे संयोगात् रसनिष्पत्तिः। तत्र हास्यरसानुकूलविभावाः, हास्यरसानुकूल अनुभावाः, तत्र व्यभिचारिभावः, एतेषां सर्वेषां संयोगात् स्थायिभावः, हासाख्यः स्थायिभावः यदा उद्बुद्धः भवति, उपचितः भवति, तर्हि हास्यरसस्य उत्पत्तिर्भवति। भवद्भिः स्थायिभावविषये, अनुभावविषये, भाव अनुभावविषये प्रोक्तम्। अस्माकं श्रोतृजनेभ्यः तेषामपि किञ्चित् तत्र बोधनं भवेत्, तथाविधं प्रतिपादयन्तु सारल्येन। को नाम भाव विभाव अनुभाव इति स्थायिभाव यथा भवद्भिः प्रोक्तं, येन रसस्य उत्पत्तिर्जायते? प्रथमं हास्यरसः यः अस्ति तस्य भेदद्वयं भवति। आत्मस्थहास्यः, परस्थहास्यः इति। एवम्। आत्मस्थहास्यरसः, परस्थहास्यरसः इति एवं प्रकारेण द्विविधः भवति हास्यरसः। यदा व्यक्तेः तत्र भवता पृष्टं विभावः कः इति। विभावः इत्युक्ते किं भवान् जानाति वा? विभावः इत्युक्ते कारणमित्यर्थः। कारणान्यथ कार्याणि इति तत्र मम्मटेन प्रतिपादितं। संसारे यानि कारणानि भवन्ति तान्येव यदि काव्ये भवन्ति तर्हि तेषां नाम भिन्नं भवति, विभावः अनुभावः इति। तत्र विभावः कारणं भवति। तत्र कारणं किं हास्यरसस्य इत्युक्ते तत्र विकृतवेषत्वं भवति, विचित्रवेषत्वं वा, विकृतवेषभूषा वा, विचित्रवेषभूषा, अपरञ्च विचित्रवाण्यापि हास्यरसः भवति, विचित्र आकृत्यापि हास्यरसः भवति, विचित्रचेष्टाभिः हास्यरसः भवति। एते सर्वेपि विभावः इति भवता ज्ञातव्यम्। तत्र अनुभावः इत्युक्ते एतेषां तत्र पालनं कार्यम्, अर्थात् यथा अनुभावः इत्युक्ते एतेषां कालः, अर्थात् कोऽपि विचित्ररूपेण वस्त्रधारणं करोति तर्हि स एव अनुभावः इति ज्ञातव्यम्। अस्तु। तर्हि अत्र सामान्यरूपेण वयं सर्वेपि जनाः संसारे एकेन नियमेन वयं जीवामः, परन्तु तस्य नियमस्य भङ्गं कुर्वन् कोऽपि विचित्ररूपेण वेषं धारयति, विचित्रमाचरति, विचित्ररूपेण भाषणं करोति, तदा हास्यरसस्य उत्पत्तिर्भवति। अस्तु। तथा न कर्तव्यम्, नियमभङ्गः न कर्तव्यः, परन्तु जीवने हास्यस्यापि आवश्यकता अस्ति इति आचार्याः उक्तवन्तः। तदर्थमेव कदाचित् विचित्रव्यवहारः अपि, तदर्थमेव नाटकेषु विदूषकस्य पात्रं भवति। मान्य महोदय, संस्कृतसाहित्यं तु वैदिककालादेव अनारतं प्रवहति। अहं बोद्धुमिच्छामि यत् किं हास्यरसस्य प्रवाहः अपि वैदिककालादेव चलति?
उत वा वैदिकवाङ्मये अपि हास्यस्य पुटः दृश्यते? अस्मिन् विषये किमस्ति भवतः अभिमतम्? उत्तमः प्रश्नः। वेदेभ्यः एव हास्यरसस्य उत्पत्तिः जाता इति मम विचारः अस्ति। परन्तु बहवः जनाः चिन्तयन्ति वेदेषु कथं हास्यरसः भविष्यति इति। यद्यपि समेषामपि रसानां महत्त्वं वर्तते, किन्तु नवरसेषु हास्यरसस्य किमस्ति माहात्म्यम् इति जनाः चिन्तयन्ति। अपरञ्च हास्येन विना जीवनमेव नास्ति वस्तुतः। यदा कस्यचित् वस्तुनः व्यक्तेः वा असाधारणम् आकारं, वेषं, व्यवहारं वा दृष्ट्वा हृदये यः हास्यभावः उत्पद्यते सः हास्यः इति कथ्यते। तदर्थं वेदेभ्यः अपि हास्यरसः अस्ति। तत्र वैदिककालादेव अनारतं प्रवहति हास्यरसः। अस्य प्राचीनतमम् उदाहरणं ऋग्वेदस्य वृषाकपि सूक्ते विद्यते। तत्र इन्द्राणि वृषाकपि इति 3 पात्राणि तस्मिन् सूक्ते वयं द्रष्टुं शक्नुमः। वृषाकपि इन्द्रस्य मित्रमिव अनुजः वा वृषाकपि भवति। एवम् उच्यते यत् उपेन्द्रहरो विष्णुः वृषाकपिः। वृषाकपि पत्न्याः नाम उषक्पायि। एवं प्रकारेण मतानि सन्ति। तत्र वेदेषु वृषाकपि सूक्ते हास्यरसः तत्र विद्यते। महोदय, मनोरञ्जनदृशा तु हास्यरसस्य महत्त्वं सर्वविदितमेव। यथा विचित्रवेषः भवद्भिः अत्र प्रतिपादितम्, आकृतयः, रूपाणि तत्। किन्तु साम्प्रतं यदा जनाः शारीरिक मानसिक आदि व्याधिभिः प्रपीडिताः सन्ति तदा भाति यत् हास्यस्य औषधत्वेन उपयोगिता वर्धतेतराम्। एतद्विषये किमस्ति प्रामाणिकं तावदुच्यताम्। हास्यं सर्वोत्तमम् औषधम् अस्ति। केचन जनाः बहु गम्भीरतया जीवननिर्वहणं कुर्वन्ति, ते कदापि न हसन्ति एव। एवं कदापि न कर्तव्यं। हासः अपि, अन्ये केचन जनाः सर्वदा हसन्ति। एवम् अस्माभिः यः हसति तस्य मनसः विस्तृतिर्भवति, प्रफुल्लता भवति, बुद्धेः विकासः भवति, मनः प्रसन्नं भवति। यतोहि मनः प्रसन्नं यावत् पर्यन्तं न भवति तस्मिन् कार्याचरणे, यस्मिन् कस्मिन् वा कार्याचरणे परिपूर्णत्वं न भवति। तदर्थम् उत्तमं हास्यं स्वास्थ्यवर्धकम्, अस्माकं जीवनोपकारकं च भवति। परन्तु किं भवान् जानाति यत् एतेन भवतः स्वास्थ्यं वस्तुतः वर्धयितुं शक्यते। हास्यस्य च शक्तिशालिनः लाभस्य सदुपयोगं कथं करणीयम् इति अस्माभिः ज्ञातव्यम्। अस्तु आचार्य, अन्तिमत्वेन अहं प्रष्टुकामये। यद्यपि अस्माकं नाट्येषु बहवः प्रसङ्गाः उपलभ्यन्ते हास्यस्य, परं संस्कृतनाट्येषु नायकस्य मुख्यसखात्वेन विदूषकाख्यः पात्रं भवति, यस्य विनोदप्रियता, हास्योन्मुखता, परिहासप्रियता, उपहासभावश्च हास्यरसोत्पादकत्वेन दृश्यन्ते। अस्य पात्रस्य विषये किमपि प्रतिपाद्यताम्? तत्र सर्वेषु नाटकेषु एकं विदूषकपात्रं भवति। यतोहि राज्ञां चरितं सामान्यरूपेण गभीरं भवति। तदर्थं मध्ये मध्ये, यतोहि तत्र नाटकमपि एकं काव्यमेव, तत्र सर्वेषु काव्येषु नाटकम् उत्तमम् इति अपि उक्तवन्तः। तदर्थं यदा एतत् काव्यं भवति, नाटकमपि, तत्र सर्वेषां रसानां वर्णनं तत्र भवेत्। तत्र हास्यरसस्यापि वर्णनं भवति। तस्य हास्यरसस्य पोषकः सामान्यरूपेण विदूषकः भवति। विदूषकस्य विचित्रवेषधारणं भवति, तुन्दिलः भवति। तुन्दिलः इत्युक्ते तस्य एवं प्रकारेण तस्य वेषः भवति। सः सर्वदा हास्यप्रियः भवति। राज्ञः मित्रं भवति, तदर्थं सः सर्वदा हास्यं करोति। परन्तु केषुचन नाटकेषु विदूषकस्य बहु अन्यानि दायित्वानि अपि भवन्ति। अस्तु आचार्य, भवद्भिः अत्र प्रतिपादितं यत् हास्यं वस्तुतः दैवीयम् औषधमस्ति। भवद्भिः अत्र साक्षात्काराय समयः प्रदत्तः, तदर्थं भवते भूयांशो धन्यवादाः समर्प्यन्ते। भवते भूरि भूरि धन्यवादाः। सम्प्रति भवन्तः शृण्वन्ति स्म संस्कृतसौरभकार्यक्रमम्। अस्माभिः सह आसीत् प्रोफेसर् उपेन्द्रराव् महोदय। अनेन साकं वार्तां करोमि स्म डॉक्टर युवराज भट्टराई। अनेन सममेव सम्पन्नताम् एति संस्कृतसौरभम्। नमो नमः।